ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु विष्णुप्रचोदयात् दशकं मुप्पत्ते श्रीकृष्णावतारम् आनन्दरूपभगवन्नयिदेवतारे प्राप्ते प्रदीप्तभवदङ्गनिरीयमाणैः कान्दिव्रजैरिव घनाघनमण्डलैर्द्यामावृण्वती विरुरुचेकिलवर्षवेला आशासु शीतलरासु पयोदतोयैराशासिताप्तिविवशेषु शसज्जनेषु नैशाकरोदयविधो निशिमध्यमायां क्लेशा बहस्त्रिजगतां त्वमिहा विरासी बाल्यस्पृशापि वपुषा दधुषा शङ्घारिवारिजगदा परिभासितेन मेघासितेन परिलेसिधसूतिगेः वक्षस्थलीसुखविलीनविलासिलक्ष्मी मन्दाक्षलक्षितकडाक्षविमोक्षभेदैः तन्मन्दिरस्य घलकं सकृदामलक्ष्मीम् उन्माजयन्निव विरेजिधवासुदेव शौरिस्तु धीरमुनिमण्डलचेतसोऽपि दूरस्थितं वबुरुदीक्ष्य निजेक्षणाभ्याम् आनन्दबाष्पपुळगोद्गमगद्गदार्द्रतुष्टाव दृष्टिमगरन्दरसम्भवन्दम् देवप्रसीद परपुरुष खेदानपाकुरु कृपा गुरुभिः कडाक्षैरित्यादितेन मुदितेन चिरं नुदो भू च नेत्रसलिलास्तृदगात्रवल्या स्तोत्रैरभिष्टुदगुणः करुणालयस्त्वं प्राचीनजन्मयुगलं प्रतिबोध्यताभ्यां मा दुर्गिरादधिध मानुषबालवेषम् त्वत्प्रेरितस्तदनु नन्दतनूजयात् व्यत्यासमारचयितुं स हि शूरसूनुः त्वां हस्तयोरधृतचित्तविधार्यमार्येरम्भोरुहस्तकलहंस किशोररम्यं जाता तदा पशुपसत्मनि योगनिद्रा निद्राविमुद्रितमधाकृतपौरलोकम् त्वत्प्रेरणात्किमिह चित्रमचेदनैर्यत् द्वारैः स्वयं व्यखडि सङ्घटितैः सुगाढम् शेषेण भूरिफणवारितवारिनाथ स्वैरं प्रदर्शितपधो मणिदीपितेन त्वां धारयन् स खलु धन्यतमः प्रदस्थे सोऽयं त्वमीश मम रोगवेगान्